श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्ण्यम् भवावाजस्य सङ्गते। ॐ दधिक्राव्नो अकारिशम् जुष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रणआयोंशितारिषत्। ॐ घृतम् मिमिक्षे घृतमस्य योनिर्घृते श्रुतो घृतम् वस्य धाम अनुष्वधमावहमादयस्व स्वाहा कृतम् वृषभपक्षि हव्यम्। ॐ मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वेर्नः सम्पोषधेः मधुनक्तमुतोषसो मधुमत्पार्थिवम् रजः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमान् अस्तु सूर्यः माध्वेर्गावो भवन्तु नः। ॐ स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवेतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमान् अदाभ्यः। ॐ याः फलिनेर्या अपला अपुष्पायाश्च पुष्पिणीः बृहत्। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो बुद्धिः प्रचोदयात्।